कथं परिष्करणीयम् इति अधुना वदामि परिष्कारविशेषः. आम् तत्र पार्श्वे वामपार्श्वे टाब् अस्ति खलु, तद् उद्घाटयतु. आह्निकशेषः इति टाब् इत्युक्ते जानाति वा? क्रोम् आ मध्ये आ अस्तु, क्रोम् मध्ये आ एतदेव क्रोम् अस्ति, एतदेव क्रोम् अस्ति, अन्यत् किमपि नास्ति. पुनः क्रोम् उद्घाटयतु. पिदधातु, तत् पिदधातु आ इदानीं उद्घाटितवती. इदानीम् उपरि सूचीम् उपरि आकर्षतु, आ उपरि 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 सम्पूर्णतया उपरि आ आकर्षतु. आ इतोपि उपरि, आ इतोपि उपरि, इतोपि आ उपरि. आ इदानीं दक्षिणपार्श्वे सूची आ सम्पूर्णतया दक्षिण दक्षिण दक्षिणपार्श्वे, आ दक्षिणपार्श्वे इत्युक्ते रैट्, सूचीम् आकर्षतु. भवत्याः सूचिः तत्रैव दृश्यते मह्यं, सूची नागता. रिमोट् कंट्रोल अनोटेट कीज आर देयर. एतद् ज़ूम् ज़ूम् इति आगच्छति वा मध्ये? न न न, तत् ज़ूम न न पुल रिक्वेस्ट विश्वास आगम स्क्रीन अस्ति. अस्तु, किं करोतु भवती. न न न, सम्यक् अस्ति. सूचीम् उपरि नयतु, उपरि नयतु सूचीम्. नीतवती. अस्तु, अहम् एकं कार्यं करोमि. किमागतम् इदानीं? विश्वास वी इज रिक्वेस्टिंग रिमोट कंट्रोल ऑफ योर स्क्रीन. ओके. कृतवती वा? अस्तु, समीचीनं. तर्हि इदानीं भवत्याः सूची कुत्र गता दृश्यते खलु? इदानीम् अत्र गच्छतु. इदानीम् अत्र कथं करणीयम् इति वदामि, अस्तु वा? अत्र कथं कार्यं रक्षणीयम् इति दृष्टव्यम्. इदानीं कथं करणीयम् इत्यपि वदामि. भवती एतद् गोपालाधीश्वरस्य आह्निकशेषः इति यदस्ति तद् भिन्न लेप्टाप् मध्ये उद्घाटयतु, वा स्क्रीन् मध्ये वा उद्घाटयतु, तत् पार्श्वे स्थापयतु. तदनन्तरम् अत्र एतद् दृष्ट्वा एतत् पाठं समीकरोतु. आदौ भागान् सम्यक्, अत्र परिभाषा इति हेडिङ्ग् कथं करणीयम् इति दर्शयामि. अत्र परिभाषा इति दृश्यते वा? तत्र हेश् हेश् स्पेस् इति स्थापयामि. एवं स्थापयामि चेत् तद् हेडिङ्ग् भवति, अस्तु वा? पुनः अधः गच्छति चेत् कालविभागः इति अस्ति. इदानीं तत्र मूलं पश्यामः, बहुवारं मूलम् उद्घाटितवती इति मन्ये. अस्तु, एतत् पिदधामि, पिदधामि. अस्तु, परिभाषा इति अस्ति. तत्र अग्रिमपुटं गच्छामि चेत् कालविभागः इति अपरः अस्ति विभागः. विभागसङ्केतम् एकं स्थापयामः, कालविभागः. तत्र पार्श्वे एतत् कोलन् अस्ति, कोलन् कोलन् न स्यात्, तस्य स्थाने निसर्गचिह्नं स्यात्. कुत्र गतं तत्? विसर्गं टैप् करोतु, पश्यामः भवती. अत्र किञ्चित् काठिन्यम् अनुभवामि अहं. विसर्गं टैप् करोतु, टैप् विसर्गम्. वेरि गुड्. तत् कोलन् टैप् कृतवती वा भवती? भवतु नाम, भवती कोलन् टैप् कृतवती वा? आं महोदये. कोलन् भिन्नं, विसर्गो भिन्नः. विसर्गं टैप् कर्तुं न जानाति वा? जानामि. लैपटॉप मध्ये कीबोर्ड देवनागरी कीबोर्ड स्थापनीयः. मम दूरवाणी मध्ये अस्ति, लैपटॉप मध्ये तस्य नास्ति. प्रयोजनं नास्ति, लैप्टाप् मध्ये स्यात्. तद् कथं स्थापयिष्यति भवती? डाउनलोड कृतवती, चेक करणी. साफ्ट्वेर् नाम किम्? सॉफ्टवेयर एकम एक निमिष महोदय, एक निमिष पृष्ट्वा वदामि. अस्तु, गूगल कीबोर्ड महोदय, गूगल् कीबोर्ड्, गूगल संस्कृत. तस्य प्रयोगं भवती शिक्षति वा पश्चात्? अथवा
अन्यदेकम् अस्ति, हा एकः विकल्पः अस्ति भाषायम् इति, हा तदपि टेलिग्राम् द्वारा प्रेषयामि, तत् स्थापयित्वा तेनापि उट्टङ्कनं शक्यते. हा अधुना हेडिङ्ग् कथम् हा इति वदन्नस्मि, अतः तद् अनुवर्तते. हा हा कालविभागः इति यदस्ति तदत्र हा हा हेश् हेश् स्पेस् हा कालविभागः हा इति करणीयम्, हा अस्तु वा? हा एवमेव हा हेडिङ्ग् करणीयं, हेडिङ्ग् करणम् एतत् हा अस्तु वा? हा तदनन्तरम् अक्षराणि यथा साधारणं भवति कथं समीकरणमिति जानाति, एवं हेडिङ्ग् हा इत्यादिकं समीकरोति. तदनन्तरं हा पेराग्राफ् भेदः कथं करणीयः इति पश्यतु. अत्र नूतनं हा पेराग्राफ् आवश्यकम् इति चिन्तयतु, सद्यः नावश्यकमस्ति, हा दर्शयामि तावदेव. हा हा कृशानन्दु इति नूतन पेराग्राफ् मध्ये स्यात्, तर्हि एकम् एम्प्टि लैन् स्यात्, तत्र लैन् नम्बर् 87 अधिकं स्थापितं, तर्हि तद् भिन्न पेराग्राफ् हा अस्तु वा? हा हा एवमेव स्थापयति चेत् तद् समान पेराग्राफ् भवति, तत्र न्यू लैन् न स्थापितं, हा स्पष्टं खलु? हा हा एवं समीकरोति. तदनन्तरम् एतत् सेव् कर्तुं विभागकरणशिक्षणम् इति टैप् करोमि. एतदेवं कृत्वा अत्र टिक् मार्क् अस्ति, तत् टिक् करोमि. अस्तु, किमर्थं तद् न गच्छति? टिक् मार्क् उपरि क्लिक् करोतु, पश्यामः. हलो, श्रूयते वा? हलो, नमस्करोमि, श्रूयते वा? श्रूयते. एवम् आगच्छति चेत् सिङ्क् पुल् अण्ड् पुश् इति करणीयं, चिन्ता नास्ति. तत् जातमिति मन्ये, पश्यामः. श्रूयते वा मया उच्यमानम्? हलो, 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 किं जातं? श्रूयते वा? श्रूयते वा? अभि अधुना श्रूयते महोदय, आहा, अधुना श्रूयते. अत्र अस्तु, परन्तु यत् करणीयं तद् भवती ज्ञातवती, किं करणीयं, कथं करणीयं, कथं सम्पादनीयम् इत्यादिकं ज्ञातवती, अतः भवती एवं कथं सम्पादनीयम् इति किञ्चित् ज्ञातवती, कथं कार्यं रक्षणीयम् इति ज्ञातवती, तदनन्तरं कथं मह्यं प्रेषणीयं ज्ञातवती, अस्तु वा? एतदनुसारेण भवती नित्यं मह्यं किमपि परिष्कृत्य प्रेषयेत्, पृष्टं खलु? नित्यं कार्यं कुर्यात्, तदनन्तरं रक्षेत्, तदनन्तरं मह्यं प्रेषयेत्. एतत् कथं करणीयमिति मया वीडियो रेकार्डिङ्ग् कृतं, तद् भवती सुखेन दृष्ट्वा तदनुसर्तुं शक्नोति, अस्तु वा? आम् महोदय, अस्तु, आम् महोदय, शुभं भूयात्, नमस्कारः. अस्तु.